नित्यायुक्तो निरैर्भवति शक्यः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतः स्वामाराज्यं हरिहरिविरिञ्चारिभिरपि प्रणन्तुं स्तोतुं वा कृतपुण्याः प्रभवति तनीयां सुं तव चरणपङ्केरुहभवम् विरिञ्चि सञ्जीवन् विरचयति लोकानविकलम् वहत्येनं शौरि कलमपि सहस्रेण शिरसां हरः संक्षुद्यैनं हरति सोत्तूलनविधिम् अविद्यानामन्तर्यमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवराभस्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभिर्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव रिपुनो हरिस्वामाराध्या प्रणतजन सौभाग्यजननी पुराणारी भूत्वा पुररिपुमपि क्षोभमनय स्वरोऽपि त्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामप्यन्तर्प्रभवति मोहाय जगताम् धनुःपौष्पं मौली मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुधायो धनरथः तथाप्येकः सर्वं हिमगिरिसुलेखामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते कनत्वाचीदामा कलिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतचन्द्रवदना धनुर्बाणान् पाशं स्फुरिमपि ददाना करतलैः पुरस्तादास्ताना पुरमधिधुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपिवाडी परिवृते मणिद्वीपे दीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्या कलिचन चिदानन्दलहरी मणिमूलाधारे कमपि मणिपूरे उतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोपीठो मध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सरसि पत्या विहरसे सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभमदृष्टवलयं स्वमात्मानं कृत्वा स्वस्तिचितपुण्ये कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि चदिन्नाभिर्शम्भोर्नवभिरविमूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुलकलाक्षत्रिवया त्रिरेखाभिः सार्धं तव चरणकोणाः परिणता त्वदीयं सौन्दर्यं तुहनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कदमपि विरञ्चि प्रभृतयः यदा
सुख्या गमनललनायान्ति मनसा तपोभिर्दुष्प्रापामपि सायुज्य पदवीं नरं वर्षीयां नयनविरसं नर्मसुजनं तवापाङ्गालोके परितमनुधावन्ति शतशः गलद्वेणीबन्धा कुचकलशविस्रस्तसिचया हठात्पृथ्व्या काञ्चो विगलितपूलायुवतयः चितौ पञ्चाशद्विसमधिकपञ्चाशदुदके पुराशे षष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासात्राण स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीराद्राक्षा मधुरिमधुरिणापणितयः कवीन्द्राणां चेतकमलवनबालातपरुचिं भजन्ते ये सन्तं कवितरुणामेव भवतीं विरञ्चिं प्रेयस्यात् तरुणतरशृङ्गारलहरी कवीराभिर्वाग्भिर्विदधति सतां रञ्जनमयीं सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याभ्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणीश्रीशरणिभिः दिवं सर्वामुर्वि मरुनिमनिमग्नां स्मरति यः भवन्तस्य त्रस्य द्वयनयना सभोर्वश्या कति कति नवीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य ददतो हराणं ध्यायेदो हरमहिषिते मन्मथकलां ससर्ज्य संक्षोभं नयति वनिता इत्यतिरघु त्रिलोकीमस्याशु भ्रमयति रविन्दुस्तनयुगां हिरन्तीमङ्गेभ्यः हिरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तलिपैव जयक्लुष्टान् दृष्ट्वा सुखयति सुधाधारशिरया कटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां हृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरीं भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवामि त्वमिति यः तदैव त्वं तस्मै दिशसि सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र सुरमकुलनीराजितपदां त्वया कृत्वा मां वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवतिरुद्रः शपयते
तिरस्कुर्वन्नेतत् स्वमपि पुरीश स्थिरयति सदा पूर्वः सर्वं तदिदमधु गृह्णाति च शिव सवाज्ञामालम्ब्य क्षणचलितयोर्भूतजगयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहनमणिकिरीटस्य निकटे स्थिताह्येते शश्वन्मुकुलितकरोत्तं समकुटाः विरञ्चिं पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति हरदो याति निधनम् वितन्द्री माहेन्द्री विरतिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति संपत्परिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यं क्रमणमशनाद्याहुतिविधिः प्रणामः संवेश सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवेल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यं क्रमणमशनाद्याहुतिविधिः प्रणामः संवेश सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामाप्यासाय प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विशतमकार्या विविशदः करालं यच्छेरं कवलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि काटन्तमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभविदः कठोरे कोटीरे सरसिजनिजं वारिमकुटं प्रणम्बे श्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभूतानां तव परिजनो विजयते स्वदेहोद्धूताभिर्गृणिहिरणिमार्गाभिरभितो निषेव्ये नित्ये त्वां महिमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्धाग्निर्विजयति राजनविधिं चतुष्षष्ट्यातन्त्रैः सकलमतिसन्धाय भुवनम् स्थितः सत्तः सिद्धिः प्रसववरतन्त्रैः पशुपतिः पुनर्बन्धेर्बन्धादखिलघटना स्वतन्त्रे ते तन्त्रं जिगितलममातीतरदिदम् शिवशक्ति कामः शिगिरधरविशीतकिरणः स्मरोऽहं सशक्रः सदनुचपरामारहरयः अमीरुल्लेखाभिस्त्रिगुलिरवसानि भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं हृदयविदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तर्हृदयैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुवयुगं तवात्मानं मन्ये भगवति नमात्मानमनघम् अतः शेषशेषी ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयो
मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायान्नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुगति भावेन बिभृशे तव ज्ञाचक्रस्थं तपनशशिकोटिच्युतिधरं परं शम्भो वन्दे परिमिलितपाशं परचिता यमाराजन् भक्त्या रतिशुचीनामविषये निरालोके लोके निवसति पालोकभुवने विशद्गौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवी मति शिवसमानव्यवसितां ययोगान्त्यायन्त्य शशिकिरणसारूप्यसरणे विदूतान्तद्वान्ता विलसति च पूर्वीव जगति समुन्नीलसंवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदा लापादष्टादशगुणितविद्या परिणति यदा दत्ते दोषाद्गुणमखिलमद्यपयैव तव स्वाधिष्ठाने पुरवहमधिष्ठाय निरतं तमीरे संवर्तं जननि महती ताञ्चमयां यदा लोके लोकान् दहति महति क्रोधकलिते यया ताया दृष्टिः शिववतारं रचयति तदित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरनया स्फुरन्नानारत्नाभरणपरिणद्देन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं पवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जङ्गे जनकजननी जगदम्बिका।